महाकवि कालिदास प्रणीतम् अभिज्ञानशाकुन्तलम् मङ्गलाचरणम्। या सृष्टिस्रष्टुराद्या वहति विधिहुतं, या हवीर्याच्च होत्री, ये द्वे कालं विधत्तः श्रुतिविषयगुणा, या स्थिता व्याप्य विश्वं, या माहुः सर्वबीजप्रकृतिरिति यया, प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिर्वतु वस्, ताभिरष्टाभिरीशः। अथ सप्तमोऽङ्कः। प्रथमोपकृतं मरुत्वतः, प्रतिपत्त्या लघुमन्यते भवान्, गणयत्यवदानविस्मितो भवतः सोऽपि न सत्क्रियागुणान्। अन्तर्गतप्रार्थनमन्तिकस्थं जयन्तमुद्वीक्ष्य कृत्स्मितेन, आमृष्टवक्षो हरिचन्दनाङ्का, मन्दारमाला हरिणापि नद्धा, सुखपरस्य हरेरुभयैः कृतं, त्रिदिवमोद्धृतदानवकण्टकम्, तव शरैरधुना नतपर्वभिः, पुरुषकेसरिणश्च पुरानखैः, सिद्ध्यन्ति कर्मसु महत्स्वपि यन्नियोज्य, सम्भावना गुणमवेहितमीश्वराणां, किं वा भविष्यदरुणस्तमसां विभेत्ता, तं चेत् सहस्रकिरणो धुरिना करिष्यत्, विच्छेत्ति शेषैः सुरसुन्दरीणां, वर्णैरमीकल्पलतांशुकेषु, विचिन्त्य गीताक्षममर्थजातं, दिवौकसस्त्वच्चरितं लिखन्ति, त्रिस्त्रोतसंवहति यो गगनप्रतिष्ठां, ज्योतिंषि वर्तयति च प्रविभक्तरश्मि, तस्य द्वितीय हरिविक्रमनिस्तमस्कं, वायोरिमं परिवहस्य वदन्ति मार्गम्, चात्कैर्निष्पतद्भिर्हरिभिरचिरभासां, तेजसा चानुलिप्तैः, गतमुपरिघनानां वारिगर्भोत्तराणां, पिशुनयति शीकरक्लिन्ननेमिः, शैलानामवरोहति वशिखरात्, उन्मज्जतां मेदिनी, पर्णाभ्यन्तरलीनतां विजहति, स्कन्धोदयात् पादपाम्, सन्तानैस्तनुभावनष्टसलिला, व्यक्तिं भजन्त्यापगाः, केन
क्षिपतेव पश्य भुवनम् मत्पार्श्वमानीयते स्वायम्भुवान्मरीचेर्यः प्रबभूव प्रजापतिः सुरासुरगुरुः सोऽत्र सपत्नीकस्तपस्यति उपोढशब्दा नरथाङ्गनिमयः प्रवर्तमानं न च दृश्यते रजः अभूतलस्पर्शतया निरुद्धतस्तवावतीर्णोऽपि रथो न लक्ष्यते वल्मीकार्धनिमग्नमूर्तिरुरसा सन्दष्टसर्पत्वचा कण्ठे जीर्णलताप्रतानवलये नात्यर्थसम्पीडितः अंसव्यापि शकुन्तनीडनिचितम् विभ्रजटामण्डलम् यत्र स्थाणुरिवाचलो मुनिरसा अभ्यर्कबिम्बं स्थितः प्राणानामनिलेन वृत्तिरुचिता सत्कल्पवृक्षे वने तो ये काञ्चन पद्मरेणुकपिशे धर्माभिषेकक्रिया ध्यानं रत्नशिलातलेषु विबुधा स्त्रीसन्निधौ संयमो यत्काङ्क्षन्ति तस्मिस्तपस्यन्त्यमी मनोरथाय नाशंसे किं बाहो स्पन्दसे वृथा पूर्वावधीरितं श्रेयो दुःखं हि परिवर्तते अर्धपीतस्तनं मातुर आमर्दक्लिष्टकेसरं प्रक्रीडितुं सिंहशिशुं बलात्कारेण कर्षति महतस्तेजसो बीजं बालोऽयं प्रतिभाति मे स्फुलिङ्गावस्थया वह्निर्ईधापेक्ष इव स्थितः प्रलोभ्य वस्तु प्रणय प्रसारितो विभाति जालग्रथिताङ्गुलिकरः अलक्ष्यपत्रान्तरमेद्धरा गया नवोषसा भिन्नमिवैकपङ्कजम् आलक्ष्य दन्तमुकुलान् निमित्तहासैरव्यक्तवर्णरमणीयवचः प्रवृत्तिन् अङ्काश्रयप्रणयिनस्तनयान् वहन्तो धन्यास्तदङ्गरजसा मलिनीभवन्ति एवमाश्रमविरुद्धवृत्तीनां संयमः किमिति जन्मतस्त्वया सत्त्वसंशयसुखोऽपि दुष्यते
कृष्णसर्पशिशुनेव चन्दनः अनेन कस्यापि कुलाङ्कुरेण स्पृष्टस्य गात्रेषु सुखं ममैवम् कामनिर्वृत्तिं चेतसि तस्य कुर्यात् यस्यायमङ्कात् कृतिनः प्ररूढः भवनेषु रसाधिकेषु पूर्वम् क्षितिरक्षार्थमुशन्ति ये निवासम् नियतैकयति व्रतानि पश्चात् तरुमूलानि गृही भवन्ति तेषाम् वसने परिधूसरे वसाना नियमक्षाममुखी धृतैकवेणिः अतिनिष्करुणस्य शुद्धशीला मम दीर्घं विरहव्रतं बिभर्ति स्मृतिभिन्नमोहतमसो दिष्ट्या प्रमुखे स्थितासि मे सुमुखी उपरागान्ते शशिनः समुपगता रोहिणी योगम् बाष्पेण प्रतिषिद्धेऽपि जयशब्दे जितं मया यत्ते दृष्टमसंस्कार पाटलोष्ठपुटं मुखं सुतनुहृदयात् प्रत्यादेश व्यलीकामपैतु ते किमपि मनसः सम्मोहो मे तदा बलवान् भूत् प्रबलतमसा मेवं प्रायाः शुभेषु हि वृत्तयः स्त्रजमपि शिरसि अन्धः क्षिप्तां धुनोत्यहि शङ्कया मोहान्मया सुतनुपूर्वमुपेक्षितस्ते यो बाष्पबिन्दुरधरं परिबाधमान तं तावदा कुटिलपाक्ष्मविलग्नमद्य बाष्पं प्रमृज्य विगतानुशयो भवेयम् पुत्रस्य ते रणशिरस्य यमग्रयायि दुष्यन्त इत्यभिहितो भुवनस्य भर्ता चापेन यस्य विनिवर्तितकर्म जातं तत्कोटिमत्कुलिशमाभरणं मघोनः प्राहुर्द्वद्दिशधा स्थितस्य मुनयो यत्तेजसा कारणम् भर्तारं भुवनत्रयस्य सुषुवे यद्यज्ञभागेश्वरम् यस्मिन्नात्मभवः परोऽपि पुरुषश्चक्रे भवायास्पदम् द्वन्द्वं दाक्षमरीचिसम्भवमिदम् तत्स्रष्टुरेकान्तरम् आखण्डलिसमो भर्ता जयन्तप्रतिमः सुतः आशिरन्यानते योग्या
पौलोमी सदृशी भव दिष्ट्या शकुन्तला साध्वी सदपत्यमिदं भवान् श्रद्धावित्तं विधिश्चेति त्रितयं तत्समागतम् उदेति पूर्वं कुसुमं ततः फलं घनोदयः प्राप्तदनन्तरं पयः निमित्तनैमित्तिकयोरयं क्रमस्तव प्रसादस्य पुरस्तु सम्पदः यथा गजो नेति समाक्षरूपे तस्मिन्नपक्रामति संशयः स्यात् पदानि दृष्ट्वा तु भवेत् प्रतीतिस्तथा विधो मे मनसो विकारः शापादसि प्रतिहता स्मृतिरोधरुक्षे भर्तर्यपेत्ततमसि प्रभुता तवैव छायानमूर्च्छति मलोपहत प्रसादे शुद्धे तु दर्पणतले सुलभावकाश रथेनानुद्घातस्तिमितगतिनातीर्णजलधिः पुरा सप्तद्वीपां जयति वसुधामप्रतिरथः इहायं सत्त्वानां प्रसभदमनात् सर्वदमनः पुनर्यास्यत्याख्यां भरत इति लोकस्य भरणात् तव भवतु विडौजाः प्राज्यवृष्टिः प्रजासु त्वमपि विततयज्ञो वज्रिणं प्रीडयस्व युगशतपरिवर्ता नयतमुभयलोका नुग्रहश्लाघनीयैः। अभिज्ञान शाकुन्तलम का भरत वाक्य। प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वती श्रुतमहतां महीयताम् ममापि चक्षपयतु नीललोहितः पुनर्भवं परिगतशक्तिरात्मभूः इति सप्तमोऽङ्कः।